ॐ अपवित्रः पवित्रवाजस्मृणकाख्यं सर्वं आसनमन्त्रस्य मृगृषिः सुतलं छन्दः श्रीकुर्मदेवतासनमे पृथिवी देवतालोकतं विष्णुं त्वं धर्माङ्ग धर्माङ्ग कुरुत्र गङ्गाप्रवास एतानि पुण्यतीर्थानि मध्याह्नकालीन देव अभिषेककाले भवन्तु य। ॐ विष्णोर्विष्णुः अद्य पुण्यानि चैत्रशुक्लचतुर्दश्यां शुभपण्डितवासरे उत्तरफाल्गुनी कन्यायां श्रीचन्द्रमसि रूपदे मिने श्रीभास्करे च द्योत्कलदिवसपावने श्रीयमुनातटे अत्रैव श्रीलोमहर्षणमने तपोस्थले तथा श्रीहनुमान्मन्दिरमनन्तरा रोमयी ग्रामभागे च जालोन उत्तरप्रदेशे गुणन्त्र गौतम गोत्रे कैलासलोचनात्मकः दुर्गाप्रसादमासाद्य कनकेश्वरकृपया करिष्येमभिषेकमारत्रे कुञ्जतर्पणं कनकेशबुद्धिशाभ्यां श्रीसत्प्रभुः तस्य पुत्रदादीक्षा स्वामी दीपकसन्मतिः दाम्पत्यजीवनमस्तु एव अस्ति मे कामना स्मृता। अद्य तस्याः मातृवचनात् मया ज्ञातं यत् हेतुः मम पूजनं भवति तस्य फलस्य वार्ता मया श्रुता। भगवान् करोतु दाम्पत्यजीवने अमृतत्वं यथा प्रयातु तथैव कृपां कुर्वन्तु प्रभु। मध्यप्रदेशमध्ये च मण्डलान्तरे आञ्जनीयेति सद्ग्रामं वासी अरुणकुमारस्य प्रेतस्य अस्तु प्रभो श्रीहरिमन्दिराश्रितमिति राजीवनेत्र कृपास्तु च अरविन्दात्मनि तथा श्रीविपिनबिहारी इति प्रभो चास्तु कृपापरा रामा अम्बायाश्च पतेश्च सौभाग्यवर्षमन्तरा श्रीवैकुण्ठगमने अस्तु फलवतीति कामना मनसि मम निधाय प्रार्थये कनकेश्वरं रक्षतु मम मानं च भक्तस्य तुच्छता मम प्रमोदात्मास्तु महेश शिवमङ्गलमाश्रितं सन्तोषाशोकमानो मे विश्वहिताय राजतां मम ता अम्बा अन्नभकिता भकित्वा अन्नपूर्णेव दत्तकृपया जगत्कल्याणकामि काम्यहं सर्वमङ्गलं श्रीकृष्णाङ्कित हेमन्त हिमत वीरसिंह तथा राजकुमार रायसिंह गोपाल माधवादयः गोरखनाथ किशोर गजाननानुलात्मनः सचिन सतीश राम ललित रविसज्जनः स्वदेश मित्ररूपेण नरसुर रविदेवाः राजेन्द्र मित्र सहोदराः च सन्तु सुखिनः चिरं। नमामि नमलानाथं बुद्धेश्वरं उमापतिं नत्तं श्रीजगन्नाथं नमामि कनकेश्वरम्। पश्यन्तु कलिमनुष्या तत्र कीदृश्यति प्रिया पवित्र आत्मस्वरूपेयं रामकृपासिसार्जिता पवित्रमानसेनात्र सत्सङ्गतिरपि तथा प्रभुकृपाधृता देहि गच्छति स्वर्गमाचिरम्। पक्षिराजेश्वर राम रक्षति शरणं सदा प्रायश्चित्तमतिं कृत्वा भजस्व तं सकृद्हरिं पतितोद्धार उद्धार वा देवो पालयति अत्र पालकः परापरे विनाभावे भजस्व परमेश्वरं पण्डितवासरे अद्य अत्र लोमहस महर्षि सद्भुवि पण्डिता आत्मा अहमस्मि अस्मि अस्मि अस्ति एव मत्या नैव करोमि अलं कण्ठवत्कृतकर्म कर्तुमपि नैव मनसि पालयति परपीडनस्य जीवने प्रभुकृपादया मया पालयति निरन्तरं प्रभुकृपादया माया पालयति निरन्तरं पुनः पुण्येन मर्त्येऽहं मुत्थान पतनं पथा प्रचलामि विना शौच्यं दुर्दिन भोग भोगिना प्रभावेन च ममेष्ट लक्ष्मीनृसिंह सत्कृपा। प्रणतोऽस्मि प्रभुमन्तः करणेन च सर्वदा। प्राणरक्षीश्वरश्चात्र बुद्धीश्वरो ममेव च प्रभुरामश्च सीता च श्रीहनुमान् प्रभुरपि प्राणाश्च मम रक्षीव रक्षतु विश्वमानवं परमाणुस्त्रसमेत सर्वास्त्राणि जगति पलकेन विनश्यन्तु प्रभुकृपाशिषा मम पण्डितजनभाषाभिः चिरा अस्तु शान्तिकामना पाखण्डजनभाषाभिः च अस्तु न अशान्तिकामना। शुक्लयजुर्वेदः पुरुषसूक्तम् 31 सहस्रशेषं पुरुषा सहस्राख्य सहस्रपा स भूमिं सर्वतस्पृतात्यतिष्ठसङ्गुणं पुरुष एवेदं सर्वं जद्भूतं यच्च भाव्यम् उतामृतशेषान् जजननाथरोति एतावांशमहिमात जायंस पुरुषः पादश विषभूतानि त्रिपादशमृतं दिवि त्रिपादूर्ध्वमुदित पुरुषपादोऽस्याहुत पुनः ततो विश्वं व्याकरणशासनशनभिः ततो विराट जायज विराज अधिपुरुषः सजतरचरी पश्यन् भूमिमतः पुरा तस्मात् यज्ञ सर्वभूत सम्पूर्ण प्रसादं पशुं तं जगवायव नारायण ग्राम्यश्च तस्मात् यज्ञ सर्वभूत रुच सामान्यगिरे छन्दांसि जगिने तस्मात् अजुः तस्मात् जायत तस्मात् जायन्ते जे के चोभयतः गावो जगिने तस्मात् तस्मात् जाता जावय तं जग्न परिष प्रोक्त्यन् पुरुषं जातमग्रत तेन देवायजन्त साध्य ऋषयश्च जे गुरत् पुरुषं वेदो कथितव्य कल्पयन् मुखं किमस्य आसीत् किं बाहु किमुरुपाद उच्यते ब्रह्मणस्य मुखमासे बाहुराजन् प्रधा गुरुतजपदमें सुन्दरजायत चन्द्रमा मनुष्यो जात चक्षुषो जायत वायुश्च प्राणसम्मुखाद् अग्निर्जायत नाभ्याजयन्तरिक्षं गुं सृष्णुजो समवर्तत पदभ्यं भूमिर्श्रोत तथा लोकान् कल्पयन् यत्पुरुषेण हविषा देवा यज्ञमकर्मत वसन्तोश्च आसीत् आदिकृष्णसरद्भिः सप्तशतं परिजत्रिसप्तसमितः कृतः देवजज्ञ तन्मानापदं पुरुषं पुरुषं यज्ञं जज्ञमयं तदेवादानि धर्मं प्रथमानाय देवानाकमहिमात सत्यं तत्र सद्य सन्ति देवाः अदेव समृद्ध पृथिवी रसा च विश्वकर्मण समवर्तताके तस्य तुष्टबीजतरोपमेति मर्त्यस्य देवतमाजनमग्रे वेदाङ्गं पुरुषं महान्तमदित्यमन्नमन्तं सदृशं अमे विदिता त्रिमूर्तिमेति नान्यपन्थविजयना लाभचन्द्रगर्भे अन्तर्जायमानो बहुलज्जायते तस्य योनि परिपुरुषं धीराः तस्मिन् तस्तु भुवनानि विश्वा जो देवी वासो जो देवानां पुरोहित पूर्वो जो देवी जातो नमो रुचाय ब्रह्मणे हृदयं ब्रह्म जनयन्तु देवाग्रे ददुब्रवन् दस्ते ब्रह्मण विद्या तस्य वै देवा सन्वसे। ओम श्री लक्ष्मी पत्न्या पार्श्वनक्षत्राणि रूपम् अस्मिन् व्याप्तम् ईशान ईशान मोम ईशान सर्वलोकम ईशान हरि ओम। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम नमो नमः। ओम हनुमते रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंग रामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंगनामाय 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 नमो नमः। ओम नमः नमः ओम नमः ओम हनुमते नमो नमः। ओम रंगनामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंगनामाय नमो नमः। ओम हनुमते नमो नमः। ओम रंगनामाय नमो नमः। ओम त्र्यंबकं यजामहे शून्यं विश्वगुणं उर्वारुकं मुक्तमुखमामृत। ओम हनुमते नमो नमः। रंगनामाय नमो नमः। ओम त्र्यंबकं यजामहे शून्यं विश्वगुणं उर्वारुकं मुक्तमुखमामृत। ओम हनुमते नमो नमः। रंगनामाय नमो नमः। ओम त्र्यंबकं यजामहे शून्यं विश्वगुणं उर्वारुकं मुक्तमुखमामृत। ओम हनुमते नमो नमः। रंगनामाय नमो नमः। ओम त्र्यंबकं यजामहे शून्यं विश्वगुणं उर्वारुकं मुक्तमुखमामृत। ओम हनुमते नमो रंगनामाय नमो नमः। ओम त्र्यंबकं यजामहे शून्यं विश्वगुणं उर्वारुकं मुक्तमुखमामृत। ओम हनुमते नमो रंगनामाय नमो नमः। ओम त्र्यंबकं यजामहे शून्यं विश्वगुणं उर्वारुकं मुक्तमुखमामृत। ओम हनुमते नमो रंगनामाय नमो नमः। ओम त्र्यंबकं यजामहे शून्यं विश्वगुणं उर्वारुकं मुक्तमुखमामृत। ओम हनुमते नमो रंगनामाय नमो नमः। ओम त्र्यंबकं यजामहे शून्यं विश्वगुणं उर्वारुकं मुक्तमुखमामृत। ओम हनुमते नमो रंगनामाय नमो नमः। ओम त्र्यंबकं यजामहे शून्यं विश्वगुणं उर्वारुकं मुक्तमुखमामृत। ओम हनुमते नमो रंगनामाय नमो नमः। ओम त्र्यंबकं यजामहे शून्यं विश्वगुणं उर्वारुकं मुक्तमुखमामृत। ओम हनुमते नमो रंगनामाय नमो नमः। ओम त्र्यंबकं यजामहे शून्यं विश्वगुणं उर्वारुकं मुक्तमुखमामृत। ओम हनुमते नमो नमः रंगनामाय नमो नमः। ओम त्र्यंबकं यजामहे शून्यं विश्वगुणं उर्वारुकं मुक्तमुखमामृत। ओम हनुमते नमो रंगनामाय नमो नमः। ओम त्र्यंबकं यजामहे शून्यं विश्वगुणं उर्वारुकं मुक्तमुखमामृत। ओम हनुमते नमो रंगनामाय नमो नमः। ओम त्र्यंबकं यजामहे शून्यं विश्वगुणं उर्वारुकं मुक्तमुखमामृत। ओम हनुमते नमो रंगनामाय नमो नमः। ओम उग्रं वीर महाविळरवरतामगुणसिंहविषणवदमुतुमुतु नमाम्यं। ओम हनुमते नमो रंगनामाय नमो। ओम उग्रं महाविळरवरतामगुणसिंहविषणवदमुतु नमाम्यं। ओम हनुमते नमो नमः रंगनामाय नमो। ओम उग्रं वीर महाविळरवरतामगुणसिंहविषणवदमुतु नमाम्यं। ओम हनुमते नमो रंगनामाय नमो नमः। ओम उग्रं महाविळरवरतामगुणसिंहविषणवदमुतु नमाम्यं। ओम हनुमते नमो रंगनामाय नमो। ओम उग्रं वीर महाविळरवरतामगुणसिंहविषणवदमुतु नमाम्यं। ओम हनुमते नमो रंगनामाय नमो। ओम उग्रं महाविळरवरतामगुणसिंहविषणवदमुतु नमाम्यं। ओम हनुमते नमो रंगनामाय नमो नमः। ओम उग्रं महाविळरवरतामगुणसिंहविषणवदमुतु नमाम्यं। ओम हनुमते नमो रंगनामाय नमो नमः। ओम उग्रं महाविळरवरतामगुणसिंहविषणवदमुतु नमाम्यं। ओम हनुमते नमो नमः रंगनामाय नमो नमः। ओम उग्रं महाविळरवरतामगुणसिंहविषणवदमुतु नमाम्यं। ओम हनुमते नमो रंगनामाय नमो नमः। ओम उग्रं महाविळरवरतामगुणसिंहविषणवदमुतु नमाम्यं। ओम हनुमते नमो रंगनामाय नमो नमः। ओम उग्रं महाविळरवरतामगुणसिंहविषणवदमुतु नमाम्यं। ओम हनुमते नमो नमः रंगनामाय नमो नमः। ओम उग्रं महाविळरवरतामगुणसिंहविषणवदमुतु नमाम्यं। ओम हनुमते नमो नमः रंगनामाय नमो नमः। ओम उग्रं महाविळरवरतामगुणसिंहविषणवदमुतु नमाम्यं। ओम हनुमते नमो नमः रंगनामाय नमो नमः। ओम उग्रं महाविळरवरतामगुणसिंहविषणवदमुतु नमाम्यं। ओम हनुमते नमो रंगनामाय नमो नमः। ओम उग्रं महाविळरवरतामगुणसिंहविषणवदमुतु नमाम्यं। ओम हनुमते नमो रंगनामाय नमो नमः। ओम उग्रं महाविळरवरतामगुणसिंहविषणवदमुतु नमाम्यं। ओम हनुमते नमो नमो नमः रंगनामाय नमो नमः। ओम उग्रं महाविष्णुवरतामगुणसिंहविषणवदमुतु नमाम्यं। ओम हनुमते नमो रंगनामाय नमो नमः। ओम दुं दुर्गायै नमो नमः। ओम हनुमते नमो नमः रंगनामाय नमो। दुं दुर्गायै नमो नमः। ओम हनुमते नमो नमः। ओम रंगनामाय नमो। ओम दुं दुर्गायै नमो नमः। ओम हनुमते नमो नमः रंगनामाय नमो। ओम दुं दुर्गायै नमो नमः। ओम हनुमते नमो नमः रंगनामाय नमो नमः। ओम दुं दुर्गायै नमो नमः। ओम हनुमते नमो नमः रंगनामाय नमो नमः। ओम दुं दुर्गायै नमो नमः। ओम हनुमते नमो नमः रंगनामाय नमो नमः। ओम दुं दुर्गायै नमो नमः। ओम हनुमते नमो नमः रंगनामाय नमो नमः। ओम दुं दुर्गायै नमो नमः। ओम हनुमते नमो नमः रंगनामाय नमो नमः। ओम दुं दुर्गायै नमो नमः। ओम हनुमते नमो नमः रंगनामाय नमो नमः। ओम दुं दुर्गायै नमो नमः। ओम हनुमते नमो नमः रंगनामाय नमो नमः। ओम नमः महाविळरवरतामगुणसिंहविषणवदमुतु ओम दुं दुर्गायै नमो नमः। ओम हनुमते नमो नमः रंगनामाय नमो नमः। ओम दुं दुर्गायै नमो नमः। ओम हनुमते नमो नमः रंगनामाय नमो नमः। ओम श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव। ओम हनुमते नमो नमः रंगनामाय नमो नमः। ओम श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव। ओम हनुमते नमो नमः रंगनामाय नमो नमः। ओम श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव। ओम हनुमते नमो नमः रंगनामाय नमो नमः। ओम श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव। ओम हनुमते नमो नमः रंगनामाय नमो नमः। ओम श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव। ओम हनुमते नमो नमः रंगनामाय नमो नमः। ओम नमः भगवते वासुदेवाय बालाजी नारायण नमो नमः। ओम हनुमते नमो रंगनामाय नमो नमः। ओम नमः भगवते बालाजी नारायणाय नमो नमः। ओम हनुमते नमो नमः रंगनामाय नमो नमः। ओम बालाजी नारायणाय नमो नमः। ओम नमः भगवते वासुदेवाय बालाजी नारायणाय नमो नमः। ओम हनुमते नमो नमः रंगनामाय नमो नमः। ओम क्लीं कृष्ण गोविंदाय गोविंद वल्लभाय नमो नमः। ओम हनुमते नमो नमः रंगनामाय नमो नमः। ओम क्लीं कृष्ण गोविंद गोविंद वल्लभाय नमो नमः। ओम हनुमते नमो नमः रंगनामाय नमो नमः। ओम क्लीं कृष्ण गोविंद गोविंद वल्लभाय नमः। ओम हनुमते नमो रंगनामाय नमो नमः। ओम क्लीं कृष्ण गोविंद गोविंद वल्लभाय नमः। ओम हनुमते नमो रंगनामाय नमो नमः। ओम श्री सीताय नमो नमो हुं हनुमते नमो नमो रंगनामाय नमो नमः। ओम श्री सीताय नमो नमो हुं हनुमते नमो नमो रंगनामाय नमो नमः। ओम श्री सीताय नमो नमो हुं हनुमते नमो नमो रंगनामाय नमो नमः। ओम श्री सीताय नमो नमो हुं हनुमते नमो नमो रंगनामाय नमो नमः। ओम श्री सीताय नमो नमो हुं हनुमते नमो नमो रंगनामाय नमो नमः। ओम रंगराधाय नमो नमो हुं हनुमते नमो नमो रंगनामाय नमो नमः। ओम रंगराधाय नमो नमो हुं हनुमते नमो नमो रंगनामाय नमो नमः। ओम रंगराधाय नमो नमो हुं हनुमते नमो नमो रंगनामाय नमो नमः। ओम सरस्वती नमो नमो हुं हनुमते नमो नमो रंगनामाय नमो नमः। ओम सरस्वती नमो नमो हुं हनुमते नमो नमो रंगनामाय नमो नमः। ओम सरस्वती नमो नमो हुं हनुमते नमो नमो रंगनामाय नमो नमः। ओम भूर्भुवः स्वः सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओम गायत्री नमो नमो हुं हनुमते नमो नमो रंगनामाय नमो नमः। ओम भूर्भुवः स्वः सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। गायत्री नमो नमो हुं हनुमते नमो नमः रंगनामाय नमो नमः। ओम गायत्री ओम भूर्भुवः स्वः सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओम गायत्री नमो नमो हुं हनुमते नमो नमो रंगनामाय नमो नमः। हरि ओं गं हरे पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलावरणं तमालम् अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताय मुग्धा मुहुर्विदधति वदने मुरारे प्रेमा कृपा प्रणिहितानि गतागतानि मालामधुकरीव महोत्करेज कामेशे सुसागरसम्भवाय विश्वामरेन्द्रपदवी भ्रमदानदख्य मानन्दहेतुरधिकं रविद्विषोऽपि एषा निशेतुमयि क्षणमीक्षणाद मिन्देवरोदरसहोदरमिन्दिराय आमीलिताख्यमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनन्दतन्त्रम् आकेकराज्ञकनीनिकपद्मनेत्रं भूतिर्भवेन्मम भुजङ्गशयङ्गनाय बाह्वन्तरे मधुरितकौस्तवेज हारावलीव हरिनीलमयी विभाति कामा प्रदा भगवतोऽपि कटाक्षमाला कल्याणमा भवतु मे कमलालयाय कालाम्बुदालिललितोरुषिकैठवारि धाराधरे स्फुरति जातडिजङ्गनेव मातु समजगतमानि सर्वभद्राणि भार्गवनन्दनाय प्राप्तं पदं प्रथमतः किल यत्प्रभावन् माङ्गल्यवाजमधुमासिनि मन्मनेन मज्जादनमन्तरमीक्षणार्थं मन्दालसनपरालयकन्यकाय दद्यादयानुपवनोद्रविणम्बुदार मस्मिन् किञ्चन विहङ्गशिशोभिषान् दुष्कर्मकर्ममपन्यचिराय दूरं नारायण प्रणयिनी नयनम्बुवाः इष्टाविशिष्टमतयोऽपि जया जयाज दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते दृष्टि प्रहुष्टकमलोदरदीप्तिरीष्ट पुष्टिं कृषिष्ट मम पुष्करभीष्टराय गिर्देवति गरुडाधुसुन्दरीति साकम्भरिशेखरवल्लभेति सृष्टिस्थितिप्रलकेलसंस्थिताय तस्यै नमस्त्रिभुवनेकगुरुस्तरोणि श्रुते नमः शुभकर्मफला प्रसूति रते नमः श्रमणे गुणार्णवाय शक्ते नमः सदपनिकेतनाय पुष्टे नमस्तु पुरुषोत्तमवल्लभाय नमस्तु नालिकनिवाननाय नमस्तु दुग्धोजन्मभूते नमस्तु सोमां सुराय नमस्तु नारायण वल्लभाय संप्रदायगणेन संप्रदायं सुराय की गुरुमामे वादगणन वासना विधि शब्दधर्मानि सरस्वती भजहरि वल्लभनि त्रिगुणपति कनकम मुखावसुष्ट शोभन प्राकर नमां जगतं जननीमशेष लोकाधिनाथ गुरुणे मम कमले कमले के बलेवतं करुणापूर्वकं अवलोकमां किञ्चन पादं सुबन्धि त्रयिमी त्रयिमे त्रिगुण नमः गुणे जागृत भाग्य भवन्ति भूत सुवर्णधर इति सीमसंग्रह गणधर सुन्दर संपूर्ण शंकर ब्रह्म गुरु विष्णु गुरु देव महेश्वर गुरु सकम परम ब्रह्म तस्मै गुरवे नमः गुरु चरणाय नमो नमः। ओम उग्रं वीरमाणर भातां गुण सिंह विष्णु नमाम्यं ओम सप्तम तिलक्ष्मी सिंह नमो नमः श्री लक्ष्मी सिंह नमो नमः। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव। त्वमेव माता पिता त्वमेव त्वमेव बन्धु सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग्। ओम श्री गुरु चरणाय नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर। परे देवी महालक्ष्मी नमोस्तुते। ओम श्री गुरुचरणाभ्य नमो नमः। गोविंद गोविंद नमो नमः। श्री हरिनारायण नमस्ते। गरुडारूढे कोळासुर भयंकरी सर्व पाप हरे देवी महालक्ष्मी नमस्तुते। ओम श्री गुरुचरणाभ्य नमो नमः। ओम श्री गुरुचरणाभ्य नमो नमः। श्री हरिनारायण नमस्ते। गरुडारूढे कोळासुर भयंकरी सर्व पाप हरे देवी महालक्ष्मी नमस्तुते। ओम श्री गुरुचरणाभ्य नमो नमः। नमस्तेस्तु महामाय श्रीपीठे सुरपूज्यते गदाहस्ते महालक्ष्मी नमस्ते। नमस्ते गरुडारूढे कोळासुर भयंकरी सर्व पाप हरे देवी महालक्ष्मी नमस्ते। ओम श्री गुरुचरणाभ्यं नमो नमः। ओम श्री हरिनारायण नमो नमः। ओम हरिहराभ्यं नमो नमः। ओम हरिहराभ्यं नमो नमः। ओम हरिहराभ्यं नमो नमः।